हरि ओम। नमो देव्यै महादेव्यै शिवाय सततं नमः। नमः प्रकृति भद्रायै नियताः प्रणतास्मतां। यथा भवन्तः सर्वेपि छात्राः इदं जानन्ति यदद्य चतुर्थी कारक प्रकरणे यत् सूत्रं वर्तते श्लाघ्रि हुं अस्था सपां गीप समानः इति सूत्राद् एव अद्य अध्यापनं भविष्यति इति सूत्रादारभ्य एव अध्यापनं भविष्यति। अतः पूर्वमहम् अस्मिन् सूत्रे घटकतया प्रविष्टानि यानि पदानि सन्ति तेषां पदानां निर्वचनं कथं भवति, अथ च पदानां निर्वचनेन सूत्रार्थः कः भवितुमर्हति इति पूर्वम् उपपादयामि। मया बारं उच्यते, पुनः पुनः उच्यते यत् यस्य सूत्रस्य व्याख्यानं कर्तव्यं भवति तद् सूत्र घटकीभूतानां पदानां यदि निर्वचनं भविष्यति अथ च तद् सूत्र घटकीभूतानां पदानां या तद् सूत्र घटकीभूतेषु पदेषु प्रकृतिः कः, प्रत्ययः कः, उभयोः सम्मिल्य अर्थः कः भवति। यदि एतादृशं ज्ञानं भवति तदा सूत्रार्थज्ञाने महत् सौकर्यं जायते। अतः पूर्वमहम् अश्लाघ्रिहृं अस्था सपां गीप्समानः इत्यस्मिन् सूत्रे घटकतया प्रविष्टानां पदानां निर्वचनं करोमि। तत्र पूर्वं पदमस्ति श्लाघ्रिहृं अस्था सपाम्, अग्रिमं पदमस्ति गीप्समानः। तो अश्लाघ्रिहृं अस्था सपाम् इति षष्ठ्याः बहुवचनं रूपम्। षष्ठ्याः बहुवचने रूपे अस्मिन् चतुर्णां धातूनां समावेशः कृतः वर्तते। श्लाघ्रि कथने धातु, हनुं अपनयने, ष्ठागति निवृत्तौ अथ च सप उपालम्भे इति चत्वारः धातवः सन्ति। चतुर्णां धातूनाम् आनपूर्वी रूपम् अर्थम् आदाय प्रातिपदिक संज्ञा भविष्यति। अथ च समेषां द्वन्द्व समासः तथा च बहुवचनम् अश्लाघ्रिहुं अस्था सपां गीप्समानः इति द्वितीयं पदम्। गीप्समानः इत्यत्र ज्ञा केनचिदाचार्येण ज्ञा धातुना निर्वचनं कृतं गीप्समानः इति पदस्य, अन्ये आचार्येण ज्ञप धातुना निर्वचनं कृतं। भवतु नाम ज्ञप धातोः निर्वचनं स्यात् अथ च ज्ञा धातोः निर्वचनं स्यात्, अर्थः समानः एव भवति। तत्र ज्ञा धातुः ज्ञानार्थके विद्यते। तो ज्ञानार्थक ज्ञा धातुना पूर्वं णिच् प्रत्ययः भवति। णिच् प्रत्यये सति अर्थ ह्री इत्यनेन सूत्रेण पुगागमः ज्ञाप इति भवति। उपधायाः ह्रस्वे कृते ज्ञप इति भवति। ज्ञप धातोः पूर्वं सन प्रत्ययः, इच्छा अर्थे सन प्रत्ययः ज्ञप सा इति भवति। आप ज्ञाप धाम ईत् इत्यनेन सूत्रेण ईत्वं भवति गीप्स इति भवति। गीप्स इत्यस्य सनाद्यन्ता धातवः इत्यनेन सूत्रेण धातु संज्ञा जायते। तदनन्तरं गीप्स इत्यस्मात् धातोः कर्मणि अर्थे सानच प्रत्ययः, कर्मणि अर्थे सानच प्रत्ययः। सानच प्रत्यय आन इति अवशिष्टं भवति। अनन्तरं सप प्रत्यय कृते सति मुगागमे कृते सति च गीप्समानः इति पदस्य साधुत्वं निर्वचनं भवति। तत्र गीप्समानः इत्यस्य कः अर्थः? तो गीप्समानः इत्यस्य बोधयितुम् इच्छति। यतोहि ज्ञा धातुः ज्ञाने, ज्ञानपदेनत्र सामान्य ज्ञानं गृह्यते, न तो मात्र चक्षुषा अथवा चक्षुरेन्द्रियेण यद् ज्ञानं भवति तद् ज्ञानमेव न गृह्यते, अथवा ज्ञानेन्द्रियेण येषां ज्ञानं भवति तद् ज्ञानमेव न गृह्यते।
किंतु ज्ञा धातुः सामान्य ज्ञाने। यदा ज्ञा धातुः सामान्य ज्ञाने भवति तदा ज्ञान इच्छा इति गीप्स इत्यस्य अर्थः जातः। सानच प्रत्ययः कर्मणि वर्तते, अतः विषयता। यथा गत दिवसे अहम उक्तवान् आसम् यद् सविषयक धातु समभिव्यहारे कर्मणि प्रत्ययानां विषयताश्रयः अर्थः। तो सविषयक धातुः अत्र वर्तते गीप्स इति धातुः। तद्धातु समभिव्यहारेण जायमानः यः सानच प्रत्ययः तस्य विषयताश्रयः अर्थः। अतः ज्ञानेच्छा विषयताश्रयः। ज्ञानस्य या इच्छा तद इच्छायाः यः विषयताश्रयः भवति सः एव गीप्समानः। अर्थात तस्य तात्पर्यम् इदम् आयाति यद् बोधयितुम् इच्छति। तो यं बोधयितुम् इच्छति येन माध्यमेन यं बोधयितुम् इच्छति। तो यः बोधयितुम् इच्छति यं बोधयितुम् इच्छति तस्यैव संप्रदान संज्ञा भवति। भवन्तः विचारयन्तु यदा कश्चन जनः कमपि स्वकीय ज्ञानं कारयितुम् इच्छति, स्वकीयां भावनां ज्ञापयितुम् इच्छति, तदा केन माध्यमेन सः स्वकीयां भावनां ज्ञापयति? तदा शब्द माध्यमेनैव। अतः एकः कर्ता भवति, अपरश्च साधनं भवति। येन साधनेन आत्मवृत्ति ज्ञानं परान् बोधयति, आत्मवृत्ति भावनां परां बोधयति। तो यम बोधयति येन माध्यमेन बोधयति यह बोधयति। यथा देवदत्तः द्विचक्रिकायानेन ग्रामं गच्छति। तो गमनानुकूलो व्यापारः देवदत्ते वर्तते। तत्र साधनं किमस्ति? द्विचक्रिकायानं। द्विचक्रिकायानेन संबंधः केन सह जायते? तो ग्रामेण सह संबंधः जायते। अतः देवदत्तः कर्ता, तद्गमन साधनमस्ति द्विचक्रिकायानं, संयोगः भवति ग्रामेण सह। तथैव तद्वदेव अत्रापि ज्ञातव्यं यद् एकः कर्ता भवति, अपरश्च भवति यद् यं बोधयितुम् इच्छति, मध्ये भवति येन माध्यमेन बोधयितुम् इच्छति। अतः निष्कर्षेण भवन्तः इदमेव जानन्तु यद् कर्ता येन माध्यमेन यं बोधयितुम् इच्छति तस्यैव संप्रदान संज्ञा भवति। अत्रापि पूर्वसूत्रेण कर्म संज्ञायाः प्राप्तिः अस्ति, किन्तु तां कर्म संज्ञां प्रबाध्य संप्रदान संज्ञा जायते। यथा गोपी कृष्णाय श्लाघते। श्लाघ्रि कथने अस्ति, कथने अर्थे धातु विद्यते श्लाघ्रि इति, किन्तु श्लाघा किं भवति? श्लाघा भवति स्तुतिः। स्तुतिः केन माध्यमेन कर्तुं शक्यते? तो स्तुतेः साधनं, स्तुतेः कारणं शब्दः एव भवितुमर्हति। अतः श्लाघारूप यत् कथनं विद्यते तद् कथनं स्तुति कुक्षि प्रविष्टः, तद् कथनं स्तुति कुक्षि प्रविष्टमेव। अतः गोपी कृष्णाय श्लाघते। तो गोप्याः आत्मवृत्ति या भावना विद्यते, तया भावनया स्तुति माध्यमेन कृष्णं ज्ञापयितुम् इच्छति, कृष्णं बोधयितुम् इच्छति। अर्थात गोपी इदं द्योतयति यत् हे कृष्ण अहम त्वां प्रशंसां करोमि इति, स्तुतिं करोमि। तो स्तुति माध्यमेन स्वकीया भावना, स्वकीयः अभिप्रायः, स्वकीयः यः स्नेहः, सः तं स्नेहं कृष्णं प्रति प्रकटयति। अतः अत्र
कर्तृत्वेन विवक्षितं पदमस्ति गोपी। गोपी पद बोध्यः यः कश्चन जनः सः स्वस्तुति माध्यमेन कृष्णं बोधयितुमिच्छति। यद अस्माकं यः भवतां अस्माकं भवन्तं प्रति यः स्नेहः तम स्नेहम इदानीं प्रकटयामि। तो शब्द माध्यमेन स्नेह प्रकटनेन च गोपी कृष्णं प्रति स्वानुरागं बोधयति। अतः यम बोधयति यम प्रतिबोधयितुम् इच्छति। तो कम प्रतिबोधयितुम् इच्छति? कृष्णं प्रतिबोधयितुम् इच्छति। अतः कृष्णस्य अत्र संप्रदान संज्ञा जाता। संप्रदान संज्ञायाः जातत्वेन अत्र चतुर्थी विभक्ति ही। तो गोपी कृष्णाय श्लाघते। द्वितीयः धातुः वर्तते हुनुं। हुनुं अपनयने इति धातुः अर्थः विद्यते अपनयनमिति। तत्र गोपी कृष्णाय हुनुते। तो गोपी कृष्णाय हुनुते इत्यत्र गोपी किं कर्तुम् इच्छति? तो गोपी कृष्णं प्रति स्वकीयं स्नेहं ज्ञापयति, बोधयितुम् इच्छति। अतः यं प्रति बोधयितुम् इच्छति सः एव गीप्समानः। और तस्य गीप्समानस्य संप्रदान संज्ञा तो गोपी कृष्णाय हनुते। गोपी कृष्णाय तिष्ठति। तिष्ठति इत्यत्र कश्चन जनः एकस्मिन् मार्गे स्थितः अस्ति। तिष्ठति तिष्ठति। तत्र अन्यः यः जनः तं पश्यति। तदा सः पृच्छति, किं भो भवान् किमर्थम् अत्र तिष्ठति? भवान् किमर्थम् अत्र स्थितः? सः उक्तवान्, अहं कृष्णाय बोधयितुम् अत्र स्थितोऽस्मि यद् कृष्णः इदं जानातु यद् अस्माकं भगवन्तं कृष्णं प्रति कीदृशः स्नेहः तं स्नेहं प्रकटयितुमेव अत्र स्थितोऽस्मि, अत्र तिष्ठनस्मि। अतः स्थितिद्वारा तिष्ठनद्वारा कृष्णं बोधयितुम् इच्छति गोपी। अतः यं बोधयितुम् इच्छति तस्यैव संप्रदान संज्ञा। एतावता कृष्णस्य संप्रदान संज्ञा। तो गोपी कृष्णाय तिष्ठति। अथ च गोपी कृष्णाय सपते। सप इत्यत्र उपालम्भनम्। उपालम्भनम् उपालम्भनम् इत्यस्य हिंदी भाषायां जनाः कथयन्ति उलाहना देना। अर्थात कोई किसी का कोई कार्य किया और जब उससे कोई अपेक्षा हुई, उस अपेक्षा को उसने पूरा नहीं कर पाया तो उसको उलाहना देते हैं, उपालंभन करते हैं कि आपका जब कार्य था तो मैं यहाँ उपस्थित था, खड़ा था, रात दिन लगा रहा, लेकिन यदा अस्माकं कार्यमस्ति तदा भवतां पार्श्वे समयः नास्ति इति इत्येव उपालंभनम्। तो गोपी कृष्णाय सपते अर्थात उपालंभनं करोति। तो उपालंभ माध्यमेन गोपी उपालंभन माध्यमेन कृष्णं बोधयितुम् इच्छति। अतः कृष्णस्य संप्रदान संज्ञा तो गोपी कृष्णाय श्लाघते। इमानि एव उदाहरणानि सन्ति अस्य सूत्रस्य। अग्रे दत्तं यत् गीप्समानः इति किम्? गीप्समानः इति किम्? तत्र अयं प्रकारः विद्यते यद् कस्मिन्नपि सूत्रे यदा कश्चन आचार्यः सूत्रघटक कस्यचित् पदस्य प्रयोजनं पृच्छति तदा तं पदं परिहाय तं पदं परित्यज्य सूत्रस्य अर्थः करणीयः। तं पदं तत्पद परित्यागे सति सूत्रस्य यः अर्थः तदर्थे कुत्र अतिव्याप्तिः। यदि सा अतिव्याप्तिः तत्पद सन्निधाने न भवति तदा तत्पदस्य तत्प्रयोजनं भवितुमर्हति। तो श्लाघ्रि हूँ अस्था सपाम
गीप्समानः इत्यस्मिन् सूत्रे प्रक्षति आचार्यः यद गीप्समानः इति पदं किमर्थम्? अर्थात यदि सूत्रे गीप्समानः इति पदं न भविष्यति तदा गीप्समानः इत्यस्य अर्थः कः अस्ति? बोधयितुम् इच्छति। अर्थात बोधयितुम् इच्छति इत्यर्थ साधकं गीप्समानः इति पदाभावे सूत्रस्य स्वरूपं भविष्यति यद श्लाघ्र्युं अस्था सपाम इति। तो श्लाघ्र्युं अस्था सपाम इत्यनेन इति इत्येव सूत्रस्वरूपे सूत्रार्थः अयमेव भवितुमर्हति। अयमेव सूत्रार्थः भविष्यति यत् श्लाघ्र्युं अस्था सपाम एषां धातूनां समभिव्याहारे संप्रदान संज्ञा भवति। यदि सामान्यतः एषां धातूनां समभिव्याहारे संप्रदान संज्ञा भविष्यति तदा गोपी देवदत्ताय श्लाघते पथि इत्यत्र पथिनः पंथाः अपि या पथिन शब्दस्यापि कर्म संप्रदान संज्ञा भविष्यति। यतोहि गीप्समान पदाभावे एषां चतुर्णां धातूनां समभिव्याहारे संप्रदान संज्ञा। तो समभिव्याहारे कस्य संप्रदान संज्ञा इति निर्धारकं गीप्समानः इति पदं तु नास्ति इदानीम्। अतः कस्यापि संप्रदान संज्ञा भविष्यति। यथा देवदत्तस्य संप्रदान संज्ञा भवत्यत्र तथैव देवदत्ताय श्लाघते पथि तद्वत् पथिन शब्दस्यापि संप्रदान संज्ञा भविष्यति। अतः गीप्समानः इति पदस्य योजनम् अवश्यमेव कर्तव्यम्। यदा च गीप्समानः इति पदस्य संयोजनं क्रियते तदा यं बोधयितुम् इच्छति तस्यैव संप्रदान संज्ञा भविष्यति। अत्र श्लाघते इत्यनेन श्लाघया स्तुति द्वारा देवदत्तम् एव बोधयितुम् इच्छति। अतः देवदत्तस्यैव संप्रदान संज्ञा पथि न बोधयितुम् इच्छति। एतावता पथि शब्दस्य अधिकरण संज्ञा जायते। अधिकरणत्वात् तत्र सप्तमी तः देवदत्ताय श्लाघते पथि इत्यस्मिन् वाक्ये पथि शब्दस्य संप्रदान संज्ञा वारणाय सूत्रे गीप्समानः इति पदम् अवश्यमेव स्वीकर्तव्यम्। द्वितीयं सूत्रं विद्यते धारेरुत्तमर्णः। धारेः उत्तमर्णः इति पदच्छेदः। धारेः षष्ठ्याः एकवचनम्, उत्तमर्णः प्रथमायाः एकवचनम्। तत्र पूर्वं धारेः इति अत्र धृङ् अवस्थाने इति धातुः वर्तते। धृङ् अवस्थानार्थक धृङ् धातोः णिच् प्रत्यये कृते सति धारि इति निष्पद्यते। षष्ठ्याः एकवचनस्य स्वरूपमस्ति धारेः इति। षष्ठ्याः एकवचनस्य रूपमस्ति धारेः इति। उत्तमर्णः ऋणे उत्तमः उत्तमर्णः। तो ऋणे उत्तमर्णः कथं भवितुमर्हति? तदात्र उत्तमर्णः शब्दः पारिभाषिकः। तत्र कः उत्तमर्णः कश्च अधमर्णः? यतः अयं श्रेष्ठः। तो श्रेष्ठता अवध्यंसे नित्य साकांक्षा वर्तते। अतः न सर्वान् अपेक्षया अयं श्रेष्ठः किंतु कस्यचिद् अपेक्षया एव श्रेष्ठत्वं भजति। तो यद अपेक्षया श्रेष्ठत्वं भजति तदनिष्ठ अपकृष्टता निरूपिता श्रेष्ठता। एवमेव अत्र उत्तमर्णः। उत्तमर्णः भवति धनस्वामी। यः जनः अपरस्य कार्यनिर्वाहाय अपरस्य जनस्य जीवन निर्वाहाय धनं ददाति सः भवति उत्तमर्णः। यच्च अपरेण धनं गृह्णाति सः भवति अधमर्णः। किंतु धनगृहीता सः एव धनगृहीता अधमर्णः भवति यः नियत समये गृहीतं धनं
प्रत्यर्पयति। सह सह धनगृहीतः जनः उत्तम अधमरणः न भवति। यः धनं गृहीत्वा कदापि न प्रत्यर्पयति। अतः अधमरणः अपि सः एव भवितुमर्हति यः निश्चिते काले निश्चिते समये गृहीतं धनं स्वीकृतं धनं अपरस्मात् स्वीकृतं धनं नियत काले प्रत्यर्पयति। यतोहि इदानीं बहूनां जनानाम् अयं स्वभावः दृश्यते यद् जनाः स्वकार्यनिर्वाहाय धनं स्वीकरोति, किन्तु तद्धनं न कदापि प्रत्यर्पयति। अतः सः अधमरणः अपि न विद्यते, तस्य काचित् संज्ञा एव न भवति। एवञ्च इदं वक्तुं शक्यते यत् जो व्यक्ति धन अपने कार्य निर्वाह के लिए दूसरे से धन लेता है और लिया हुआ धन कार्य हो जाने के बाद, व्यवस्था संपादित हो जाने के बाद कहीं से भी व्यवस्था करके उसको निश्चित समय में वापस कर देता है, वो तो अधमर्ण कहलाएगा और धन देने वाला उत्तमर्ण कहलाएगा। लेकिन बहुत लोगों का ऐसा स्वभाव है कि मन में यह भावना रहती है कि हम उससे पैसा ले लेंगे अपना कार्य निर्वाह के लिए, और कार्य निर्वाह के अनंतर ये मन में रहता है कि हम वापस ही नहीं करेंगे। तो जो व्यक्ति ले करके वापस नहीं करता है वह अधमर्ण की कोटि में भी नहीं आता है। अतः ऋणगृहीता, वही ऋणगृहीता अधमर्ण की संज्ञा में आता है, वही ऋणगृहीता अधमर्ण की कोटि में आता है जो लिया हुआ धन एक निश्चित समय में वापस कर दे। तो अनेन सूत्रेण धारेः उत्तमरणः इत्यनेन सूत्रेण उत्तमरणस्य संप्रदान संज्ञा उत्तमरणस्य संप्रदान संज्ञा विधीयते। अर्थात यह दाता अस्ति, यह धनस्वामी अस्ति, तद धनस्वामी वाचकस्य पदस्यैव संप्रदान संज्ञा अनेन सूत्रेण विधीयते। यथा उदाहरणं दत्तमस्ति, भक्ताय धारयति मोक्षम